श्री आञ्जनेयस्तोत्रम्। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभम् इम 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। श्रीनरसिंहस्तुतिः। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितौ पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये। देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत। विद्या विद्ये भवन् सत्यम् असत्यं त्वं विषामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्तकर्मभोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय। सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वतायै सुरेश्वर यास्ति सा गोचरा वाचां मनसां च विशेषणा ज्ञानिना न परिच्छेद्या तां वन्देश्वरीं पराम्। ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽस्खिलस्य यः नमस्तस्मै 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 महात्मने नामरूपं न यस्येको योऽस्तित्वेनोपलभ्यते यस्यावताररूपाणि समर्चन्ति दिवौकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने योऽन्तष्ठिन्न शेषस्य पश्यति स शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं। नमोऽस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः यत्रोतमेतत् प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः।
ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः। श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान्। प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत। नाथ योनि सहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि या प्रीतिरविवेकानां विषयेष्वनपायिनी त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। श्रीमङ्गलागौरी स्तोत्रम्। ओम रक्ष रक्ष जगन्माते देवी मंगलचंडिके हारिके विपदारार्षे हर्षमंगलकारिके हर्षमंगलदक्षे च हर्षमंगलदायिके शुभे मंगलदक्षे च शुभे मंगलचंडिके मंगले मंगलार्हे च सर्वमंगलमंगले सता मंगलदे देवी सर्वेषां मंगलालये पूज्ये मंगलवारे च मंगलाभीष्टदेवते पूज्ये मंगलभूपस्य मनुवंशस्य सन्ततं मंगलाधिष्ठात देवी मंगलांच मंगले संसारमंगलाधारे पारे च सर्वकर्मणां देव्याश्च मंगलम स्तोत्रं यः शृणोति समाहितः प्रतिमंगलवारे च पूज्ये मंगलसुखप्रदे तन्मंगलं भवेत् तस्य न भवेत् तद्मंगलं वर्धते पुत्रपौत्रश्च मंगलं च दिने दिने माम रक्ष रक्ष ओम मंगल मंगले। रम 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्रा करालं रम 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रम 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रम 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेद वेदांगदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभम् इम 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। श्रीनरसिंहस्तुतिः। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितौ पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः
एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवन् सत्यम् असत्यं त्वं विषामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्तकर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वताय सुरेश्वर यास्तेषा गोचरा वाचां मनसां च विशेषणा ज्ञानिनां परिच्छेद्या तां वन्देश्वेश्वरीं पराम् ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽस्खिलस्य यः नमस्तस्मै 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 महात्मने नामरूपं न यस्येको योऽस्तित्वेनोपलभ्यते यस्यावताररूपाणि समर्चन्ति दिवोकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने योऽन्तष्ठिन्न शेषस्य पश्यति स शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं नमोऽस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः यत्रोतमेतत् प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान् प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत नाथ योनिसहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि या प्रीतिरविवेकानां विषयेष्वनपायिनी त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। श्रीमङ्गलागौरी स्तोत्रम्। ॐ रक्ष रक्ष जगन्माते देवी मङ्गलचण्डिके हारिके विपदारार्षे हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सता मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्ये मङ्गलवारे च मङ्गलाभीष्टदेवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात देवी मङ्गलाञ्च मङ्गले संसारमङ्गलाधारे पारे च सर्वकर्मणां देव्याश्च मङ्गलं स्तोत्रं यः शृणोति समाहितः प्रतिमङ्गलवारे च पूज्ये मङ्गलसुखप्रदे तन्मङ्गलं भवेत् तस्य न भवेत् तद्मङ्गलं वर्धते पुत्रपौत्रश्च मङ्गलं च दिने दिने मां रक्ष रक्ष ॐ मङ्गलमङ्गले। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि।
खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभम् इम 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि। श्रीनरसिंहस्तुतिः। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितौ पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवन् सत्यम् असत्यं त्वं विशामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्तकर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वतायै सुरेश्वर यास्तेषा गोचरा वाचां मनसां च विशेषणा ज्ञानिना न परिच्छेद्या तां वन्देश्वेश्वरीं पराम्। ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽस्खिलस्य यः नमस्तस्मै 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 महात्मने नाम रूपं न यस्येको योऽस्तित्वेनोपलभ्यते यस्यावतार रूपाणि समर्चन्ति दिवोकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने योऽन्तष्ठिन्न शेषस्य पश्यति शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं नमोऽस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः यत्रोतमेतत् प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः। ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान्
प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत नाथ योनि सहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि या प्रीतिरविवेकानां विषयेष्वनपायिनी त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। श्रीमङ्गलागौरी स्तोत्रम्। ॐ रक्ष रक्ष जगन्माते देवी मङ्गलचण्डिके हारिके विपदारार्षे हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सता मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्ये मङ्गलवारे च मङ्गलाभीष्टदेवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात देवी मङ्गलाञ्च मङ्गले संसारमङ्गलाधारे पारे च सर्वकर्मणां देव्याश्च मङ्गलं स्तोत्रं यः शृणोति समाहितः प्रतिमङ्गलवारे च पूज्ये मङ्गलसुखप्रदे तन्मङ्गलं भवेत् तस्य न भवेत् तद्मङ्गलं वर्धते पुत्रपौत्रश्च मङ्गलं च दिने दिने मां रक्ष रक्ष ॐ मङ्गलमङ्गले। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्रा करालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभम् इम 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। श्रीनरसिंहस्तुतिः। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितो पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवन् सत्यम् असत्यं त्वं विषामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्तकर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो
त्वां योगिनश्चिन्तयन्ति त्वां यजन्ते च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वताय सुरेश्वर यास्तेषा गोचरा वाचां मनसां च विशेषणा ज्ञानिनां परिच्छेद्या तां वन्देश्वेश्वरीं पराम् ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽस्खिलस्य यः नमस्तस्मै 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 महात्मने नाम रूपं न यस्येको योऽस्तित्वेनोपलभ्यते यस्यावतार रूपाणि समर्चन्ति दिवोकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने योऽन्तष्ठिन्न शेषस्य पश्यति स शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं नमोऽस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः यत्रोतमेतत् प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान् प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत नाथ योनिसहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि या प्रीतिरविवेकानां विषयेष्वनपायिनी त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः श्रीमङ्गलागौरी स्तोत्रम् ॐ रक्ष रक्ष जगन्माते देवी मङ्गलचण्डिके हारिके विपदारार्षे हर्षमङ्गलकारिके हर्षमङ्गलदक्षे च हर्षमङ्गलदायिके शुभे मङ्गलदक्षे च शुभे मङ्गलचण्डिके मङ्गले मङ्गलार्हे च सर्वमङ्गलमङ्गले सता मङ्गलदे देवी सर्वेषां मङ्गलालये पूज्ये मङ्गलवारे च मङ्गलाभीष्टदेवते पूज्ये मङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठात देवी मङ्गलाञ्च मङ्गले संसारमङ्गलाधारे पारे च सर्वकर्मणां देव्याश्च मङ्गलं स्तोत्रं यः शृणोति समाहितः प्रतिमङ्गलवारे च पूज्ये मङ्गलसुखप्रदे तन्मङ्गलं भवेत् तस्य न भवेत् तद्मङ्गलं वर्धते पुत्रपौत्रश्च मङ्गलं च दिने दिने मां रक्ष रक्ष ॐ मङ्गलमङ्गले रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्राकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभं
इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपम् सं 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 सावधानं सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि श्रीनरसिंहस्तुतिः नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितो पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवन् सत्यम् असत्यं त्वं विषामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्तकर्मभोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वतायै सुरेश्वर यास्तेषा गोचरा वाचां मनसां चाविशेषणा ज्ञानिना न परिच्छेद्या तां वन्देश्वेश्वरीं पराम् ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽस्खिलस्य यः नमस्तस्मै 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 महात्मने नामरूपं न यस्येको योऽस्तित्वेनोपलभ्यते यस्यावताररूपाणि समर्चन्ति दिवौकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने योऽन्तष्ठिन्न शेषस्य पश्यति स शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं नमोऽस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः यत्रोतमेतत्प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान् प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत नाथ योनिसहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि या प्रीतिरविवेकानां विषयेष्वनपायिनी
त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। श्रीमङ्गला गौरी स्तोत्रम्। ओम रक्ष रक्ष जगन्माते देवी मंगलचंडिके हारिके विपदारार्षे हर्षमंगलकारिके हर्षमंगलदक्षे च हर्षमंगलदायिके शुभे मंगलदक्षे च शुभे मंगलचंडिके मंगले मंगलार्हे च सर्वमंगलमंगले सता मंगलदे देवी सर्वेषां मंगलालये। पूज्ये मंगलवारे च मंगलाभीष्टदेवते पूज्ये मंगलभूपस्य मनुवंशस्य सन्ततं मंगलाधिष्ठात देवी मंगलांच मंगले संसार मंगलाधारे पारे च सर्वकर्मणां देव्याश्च मंगलम स्तोत्रं यः शृणोति समाहितः प्रतिमंगलवारे च पूज्ये मंगलसुखप्रदे तन्मंगलं भवेत् तस्य न भवेत् तद्मंगलं वर्धते पुत्रपौत्रश्च मंगलं च दिने दिने माम रक्ष रक्ष ओम मंगल मंगले। रम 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्रा करालं रम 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रम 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रम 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेद वेदांगदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभम् इम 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयसं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि। श्रीनरसिंहस्तुतिः। नमस्ते पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितो पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये। देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवन् सत्यम् असत्यं त्वं विषामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्तकर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं
तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय। सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वताय सुरेश्वर। यास्ति सा गोचरा वाचां मनसां च विशेषणा ज्ञानिना न परिच्छेद्या तां वन्देश्वरीं पराम्। ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽखिलस्य यः। नमस्तस्मै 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 महात्मने नाम रूपं न यस्येको योऽस्तित्वेनोपलभ्यते। यस्यावतार रूपाणि समर्चन्ति दिवौकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने। योऽन्तष्ठिन्न शेषस्य पश्यति स शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं। नमोऽस्तु विष्णवे तस्मै यस्याभिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः। यत्रोतमेतत् प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः। ओम नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः। यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः। श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने। अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान्। प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत। नाथ योनि सहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि। या प्रीतिरविवेकानां विषयेष्वनपायिनी त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु। नमस्ते पुंडरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे। नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। श्रीमंगला गौरी स्तोत्रम्। ओम रक्ष रक्ष जगन्माते देवी मंगलचंडिके हारिके विपदारार्षे हर्षमंगलकारिके हर्षमंगलदक्षे च हर्षमंगलदायिके शुभे मंगलदक्षे च शुभे मंगलचंडिके मंगले मंगलार्हे च सर्वमंगलमंगले सता मंगलदे देवी सर्वेषां मंगलालये। पूज्ये मंगलवारे च मंगलाभीष्टदेवते पूज्ये मंगलभूपस्य मनुवंशस्य सन्ततं मंगलाधिष्ठात देवी मंगलाञ्च मंगले संसारमंगलाधारे पारे च सर्वकर्मणां देव्याश्च मंगलम स्तोत्रं यः शृणोति समाहितः प्रतिमंगलवारे च पूज्ये मंगलसुखप्रदे तन्मंगलं भवेत् तस्य न भवेत् तद्मंगलं वर्धते पुत्रपौत्रश्च मंगलं च दिने दिने मां रक्ष रक्ष ओम मंगलमंगले। रम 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्ट्रा करालं रम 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रम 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रम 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवता सुप्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि। इम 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 इन्द्रवन्द्यं जलनिधिसकलं सौम्रसाम्राज्यलाभम् इम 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं
सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंस हंसं सकलदिशयशं रामदूतं नमामि। श्रीनरसिंहस्तुतिः। नमस्ते पुंडरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वकालात्मन् नमस्ते तिग्मचक्रिणे ब्रह्मत्वे सृजते विश्वं स्थितौ पालयते पुनः रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये। देवायक्षासुराः सिद्धा नागा गन्धर्वकिन्नराः पिशाचाराक्षसाश्चैव मनुष्याः पशवस्तथा पक्षिणः स्थावराश्चैव पिपीलिकसरीसृपाः भूरापोऽग्निर्नभो वायुः शब्दः स्पर्शस्तथा रसः रूपं गन्धो मनो बुद्धिरात्मा कालस्तथा गुणाः एतेषां परमार्थश्च सर्वमेतत्त्वमच्युत। विद्या विद्ये भवन् सत्यम् असत्यं त्वं विषामृते प्रवृत्तं च निवृत्तं च कर्म वेदोदितं भवान् समस्त कर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलं च यत् मय्यन्यत्र तथान्येषु भूतेषु भुवनेषु च तवैव व्याप्तिरेश्वर्य गुणसंसूचिकी प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ति च याचगाः हव्यकव्यभुगेकस्त्वं पितृदेवस्वरूपधृक् रूपं महत्ते स्थितमत्र विश्वं ततश्च सूक्ष्मं जगदेतदीश रूपाणि सर्वाणि च भूतभेदास्तेष्वन्तरात्माख्यमतीव सूक्ष्मं तस्माच्च सूक्ष्मादिविशेषणानामगोचरे यत् परमात्मरूपं किमप्यचिन्त्यं तव रूपमस्ति तस्मै नमस्ते पुरुषोत्तमाय। सर्वभूतेषु सर्वात्मं या शक्तिरपरा तव गुणाश्रया नमस्तस्यै शाश्वताय सुरेश्वर यास्तेषा गोचरा वाचां मनसां चाविशेषणा ज्ञानिनां परिच्छेद्या तां वन्देश्वेश्वरीं पराम्। ॐ नमो वासुदेवाय तस्मै भगवते सदा व्यतिरिक्तं न यस्यास्ति व्यतिरिक्तोऽस्खिलस्य यः नमस्तस्मै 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 महात्मने नाम रूपं न यस्येको योऽस्तित्वेनोपलभ्यते यस्यावतार रूपाणि समर्चन्ति दिवोकसः अपश्यन्तः परं रूपं नमस्तस्मै महात्मने योऽन्तष्ठिन्न शेषस्य पश्यति स शुभाशुभं तं सर्वसाक्षिणं विश्वं नमस्ये परमेश्वरं। नमोस्तु विष्णवे तस्मै यस्या भिन्नमिदं जगत् ध्येयः स जगतामाद्यः स प्रसीदतु मे व्ययः यत्रोतमेतत् प्रोक्तं च विश्वमक्षरमव्ययम् आधारभूतः सर्वस्य स प्रसीदतु मे हरिः। ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं सर्वसंश्रयः। श्रीभगवानुवाच सर्वगत्वादतन्तस्य स एवाहमवस्थितः मत्तः सर्वमहं सर्वं मयि सर्वं सनातने अहमेवाक्षयो नित्यः परमात्मात्मसंश्रयः ब्रह्मसंज्ञोऽहमेवाग्रे तथान्ते च परः पुमान्। प्रह्लाद उवाच देव प्रपन्नार्तिहर प्रसादं कुरु केशव अवलोकनदानेन भूयो मां पावयाच्युत नाथ योनिसहस्रेषु येषु येषु व्रजाम्यहं तेषु चे स्वाच्युता भक्तिरच्युतास्तु सदा त्वयि या प्रीतिरविवेकानां विषयेष्वनपायिनी त्वामनुस्मरतः सा मे हृदयान्मा परपर्सतु। नमस्ते पुंडरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते तिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। श्रीमङ्गलागौरी स्तोत्रम्।
ओम रक्ष रक्ष जगन्माते देवी मंगलचंडिके हारिके विपदारार्षे हर्षमंगलकारिके हर्षमंगलदक्षे च हर्षमंगलदायिके शुभे मंगलदक्षे च शुभे मंगलचंडिके मंगले मंगलार्हे च सर्वमंगलमंगले सता मंगलदे देवी सर्वेषां मंगलालये पूज्ये मंगलवारे च मंगलाभीष्टदेवते पूज्ये मंगलभूपस्य मनुवंशस्य सन्ततं मंगलाधिष्ठात देवी मंगलाञ्च मंगले संसार मंगलाधारे पारे च सर्वकर्मणां देव्याश्च मंगलम स्तोत्रं यः शृणोति समाहितः प्रतिमंगलवारे च पूज्ये मंगलसुखप्रदे तन्मंगलं भवेत् तस्य न भवेत् तद्मंगलं वर्धते पुत्रपौत्रश्च मंगलं च दिने दिने मां रक्ष रक्ष ओम मंगल मंगले।